सनातनधर्मरक्षणार्थं भगवद्गीतारक्षणार्थं विशेषकार्यं करोति। अतः नरेन्द्रमहोदयस्य इन्विटेशन् श्रीकृष्णेन दत्तम्। एवं पवनकल्याणमहोदयश्च सनातनधर्मरक्षणार्थं हिन्दूधर्मरक्षणार्थं विशेषकार्यं विशेषप्रयत्नं करोति। अतः श्रीकृष्णः तस्यापि इन्विटेशनम् आमन्त्रणं दत्तवान्। तम् आहूय विशेष अनुग्रहं कृतवान्। भगवद्गीता उत्सव समारोपसमारम्भः। भगवद्गीता सन्देशः न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। कृष्णः वदति कल्याणकर्ता सर्वदा वर्धते, तस्य कापि हानिः नास्ति। न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति इति